पठामः। नवसप्तमीय 970तमः पृष्ठः 79th पेज्। यथोदाहरणं रिक्तस्थानानि पूरयता। तवतु प्रत्ययान्तं रूपं पुंलिङ्गे। वयं भूतकालमिति वदामः किल, पठति पठितवान्। तवतु प्रत्ययान्तरूपमिति अस्य वक्तव्यम्। What is tavatu pratyaya? भूतकालं निदर्शयति, past tense. पठितवान्, लिखितवान्, तवतु प्रत्ययम्, उक्तवान्। तवतु प्रत्ययान्तं रूपम्। अत्र वयं पुंलिङ्गस्य एकवचन द्विवचन बहुवचन रूपाणि जानीमः। लट् लकार रूपस्य क्रियापदम् अत्र दत्तमस्ति। पठति। तवतु प्रत्ययान्त रूपाणि एकवचने द्विवचने बहुवचने। पठति, पठितवान्, पठितवन्तौ, पठितवन्तः। इच्छति, इष्टवान्, इष्टवन्तौ, इष्टवन्तः। करोति, कृतवान्, कृतवन्तौ, कृतवन्तः। गायति, गीतवान्, गीतवन्तौ, गीतवन्तः। धरति, धृतवान्, धृतवन्तौ, धृतवन्तः। भजति, भक्तवान्, भक्तवन्तौ, भक्तवन्तः। क्रीडति, क्रीडितवान्, क्रीडितवन्तौ, क्रीडितवन्तः। नयति, नीतवान्, नीतवन्तौ, नीतवन्तः। गर्जति, गर्जितवान्, गर्जितवन्तौ, गर्जितवन्तः। भ्रमति, भ्रमितवान्, भ्रमितवन्तौ, भ्रमितवन्तः। शृणोति, श्रुतवान्, श्रुतवन्तौ, श्रुतवन्तः। तपति, तप्तवान्, तप्तवान्, तप्तवन्तौ, तप्तवन्तः। यत्र सन्देहः अस्ति सः दत्तवान्, तद् दृष्ट्वा वयं बोधयति, बोधितवान्, बोधितवन्तौ, बोधितवन्तः। लिखति, लिखितवान्, लिखितवन्तौ, लिखितवन्तः। हसति, हसितवान्, हसितवन्तौ, हसितवन्तः। नमति, नतवान्, नतवन्तौ, नतवन्तः। ददाति, दत्तवान्, दत्तवन्तौ, दत्तवन्तः। पृच्छति, पृष्टवान्, पृष्टवन्तौ, पृष्टवन्तः। ब्रूते, उक्तवान्, उक्तवन्तौ, उक्तवन्तः। Bruta means say, to tell. उक्तवान्। ब्रूते लट् लकारे आत्मनेपदी। अत्र यदा वयं तवतु प्रत्ययं प्रयोगं कुर्मः, उक्तवान्, उक्तवन्तौ, उक्तवन्तः। ब्रूतवान्, ब्रूते, ब्रूतवान् नास्ति, नास्ति। It cannot be used. ईक्षते, ईक्षितवान्, ईक्षितवन्तौ, ईक्षितवन्तः। लभते, लब्धवान्, लब्धवन्तौ, लब्धवन्तः। आस्ते, अस्ति इति, इति आत्मनेपदे आस्ते। अस्ति। आसितवान्, आसितवन्तौ, आसितवन्तः। अस्ति, तत् लट् लकारं लट् लकारे परस्मैपदी। आस्ते आत्मनेपदी। तृतीयं पश्यतु। अत्र स्त्रीलिङ्गस्य तवतु प्रत्ययान्तं रूपं स्त्रीलिङ्गे। पिबति, पीतवती,
पीतवत्यौ पीतवत्यः एकवचनं द्विवचनं बहुवचनं ಇದು by heart these are to be by hearted not necessarily these all automatically will get by heart once you see some examples karoti kritavati kritavatyau kritavathyah vadati uditavati uditavatyau uditavatyah स्त्रीलिंगम् अस्ति पश्यति दृष्टवती दृष्टवत्यौ दृष्टवत्यः गच्छति गतवती गतवत्यौ गतवत्यः क्षिपति क्षिप्तवती क्षिप्तवत्यौ क्षिप्तवत्यः जपति जपितवती जपितवत्यौ जपितवत्यः नयति नीतवती नीतवत्यौ नीतवत्यः what is nayati to take away माता पुत्रं पाठशालां नयति माता पुत्रं नीतवती पाठशालां तिष्ठति स्थितवती स्थितवत्यौ स्थितवत्यः कूजति कूजितवती कूजितवत्यौ कूजितवत्यः कूजति न कोयिल कूजति ओके कोयिल कूजति पक्षिणः शब्दम् पृच्छति पृष्टवती पृष्टवत्यौ पृष्टवत्यः कथयति कथित टू टेल कथयति कथितवती कथितवत्यौ कथितवत्यः शृणोति श्रुतवती श्रुतवत्यौ श्रुतवत्यः हसति हसितवती हसितवत्यौ हसितवत्यः चलति चलितवती चलितवत्यौ चलितवत्यः क्रीडति क्रीडितवती क्रीडितवत्यौ क्रीडितवत्यः गायति गीतवती गीतवत्यौ गीतवत्यः तपति तप्तवती तप्तवत्यौ तप्तवत्यः शेते टू स्लीप शयितवती शयितवत्यौ शयितवत्यः जानीते ज्ञातवती ज्ञातवत्यौ ज्ञातवत्यः यतते यतवती यतवत्यौ यतवत्यः यतते न टू ट्राई लभते लब्धवती लब्धवत्यौ लब्धवत्यः एकाशीति पृष्ठे चतुर्थः प्रश्नः ह्यः भवान् भवती किं किं कृतवान् किं किं कृतवती इति पञ्चवाक्यानि लिखता भवतः एतत् गृहकार्यमस्ति अहं ह्यः एकं संस्कृतगीतं लिखितवान् अहम् एकं पुस्तकं पठितवान् अहम् एकं लेखनं लिखितवान् अहं दूरदर्शनं मध्ये दृष्टवान् दूरदर्शनं दृष्टवान् अहं मोदकं खादितवान् उत्तमम् अहं अद्य संस्कृतपाठं पठितवान् उत्तमम् तथा ते तवतु प्रत्ययान्तरूपाणि भूतकाले तत् वक्तुं शक्यते रिक्तस्थानानि तवतु प्रत्ययान्तरूपैः पूरयता अहम् आश्रमं गतवान् उदाहरणं गम् धातोः गतवान् त्वं तत्र कदा गतवान्
वयं एकस्य वृद्धस्य जीवनकथां वयं बहुवचनं श्रुतवन्तः सः पूर्वं योगशास्त्रं पठितवान् एकवचनमस्ति प्रथमपुरुषे तत्र निपुणतां प्रापितवान् किन्तु जीवने तत् न आनीतवान् तत्र निपुणतां प्रापितवान् he extended skill किन्तु जीवने तत् न आनीतवान् he has not implemented that in his life आनीतवान् तेन दुःखं प्राप्तवान् दुःखं प्रापितं तेन दुःखं प्रापितं by him the worry is extended प्रापितं दुःखं प्रापितं कुत्रापि ज्ञानं न दत्तवान् अनन्तरं वृद्धाश्रमम् आगतवान् किं त्वम् एतां घटनां श्रुतवान् यूयं तत्र यूयं मध्यमपुरुष बहुवचनं स्थापितवन्तः यूयं तत्र स्थापितवन्तः आवाम् एतस्मिन् विषये चिन्तनं आवां द्विवचनं कृतवन्तौ वयं जीवने योगशास्त्रं वयं बहुवचनमस्ति जीवने योगशास्त्रम् आचरितवन्तः बहुवचनम् आचरितवन्तः कुरुक्षेत्रे कौरवपाण्डवाः युद्धं कृतवन्तः बहुवचनं कौरवपाण्डवाः युद्धं कृतवन्तः अर्जुनः सैन्यम् ईक्षितवान् उत्तमम् स्थापयामः अनन्तरं